ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच अथो व्रजन् राजपथेन माधवस्त्रिजं गृहीताङ्गविलेपभाजना विलोक्य कुब्जां युवतीं वराननां पप्रच्छयान्तीं प्रहसन् रसप्रदः। का त्वं वरोर्वेददुहानुलेपनं कस्याङ्गने वा कथयस्व साधुनः। देह्यावयोरङ्गविलेपमुत्तमं श्रेयस्ततस्तेन चिराद्भविष्यति। सैरन्ध्युवाच दास्यस्म्यहं सुन्दरकंससम्मता त्रिवक्त्रनामाह्यनुलेपकर्मणि मद्भावितं भोजपतेरतिप्रियं विना युवाङ्कोऽन्यतमस्तदर्हति। रूपपेशलमाधुर्यहसितालापवीक्षितैः धर्षितात्मा ददौ सान्द्रमुभयोरनुलेपनम्। ततस्तावङ्गरागेण स्ववर्णेतरशोभिना सम्प्राप्तपरभागेन शुशुभातेऽनुरञ्जितौ। प्रसन्नो भगवान् कुब्जां त्रिवक्त्रां रुचिराननां ऋज्वें कर्तुं मनश्चक्रे दर्शयन् दर्शने फलम्। पद्भ्यामाक्रम्य प्रपदेद्व्यङ्गुल्युत्तानपाणिना प्रगृह्य चुबुकेऽध्यात्ममुदनीनमदच्युतः। सा तदर्जुसमानाङ्गी बृहच्छ्रोणिपयोधरा मुकुन्दस्पर्शनात् सद्यो बभूव प्रमदोत्तमा। ततो रूपगुणौदार्यसम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य स्मयन्ती जातहृच्छया। एहि वीरगृहं यामो न त्वां त्यक्तुमिहोत्सहे त्वयोन्मथितचित्तायाः प्रसीद पुरुषर्षभा। एवं स्त्रिया याच्यमानः कृष्णो रामस्य पश्यतः मुखं वीक्ष्यानुगानाञ्च प्रहसंस्तामुवाचः। एष्यामि ते गृहं शुभ्रोः पुंसामाधिविकर्शनम् साधितार्थो गृहाणान्नः पान्थानां त्वं परायणम्। विसृज्य माध्यावाण्यातां व्रजन्मार्गे वणिक्पथैः नानोपायनताम्बूलस्रग्गन्धैः साग्रजोर्चितः। तद्दर्शनस्मरक्षोभादात्मानन्नाविदन् स्त्रियः विस्रस्तवासः कबरवलयालेख्यमूर्तयः। ततः पौरान् पृच्छमानो धनुषस्थानमच्युतः तस्मिन् प्रविष्टो ददृशे धनुरैन्द्रमिवाद्भुतम्। पुरुषैर्बहुभिर्गुप्तमर्चितं परमर्धिमत् वार्यमाणो नृभिः कृष्णः प्रसह्य धनुराददे। करेण वामेन सलीलमुद्धृतं सज्यं च कृत्वा निमिषेण पश्यताम्। नृणां विकृष्य प्रबभञ्जमध्यतो यथेक्षुदण्डं मदकर्युरुक्रमः। धनुषो भज्यमानस्य शब्दः खं रोदसी दिशः। पूरयामासयं श्रुत्वा कंसस्त्रासमुपागमत्। तद्रक्षिणः सानुचराः कुपितातताजिनः ग्रहीतुकामा आवव्रुर्गृह्यतां बध्यतामिति। अथ तान् दुरभिप्रायान् विलोक्य बलकेशवौ क्रुद्धौ धन्वनादाय शकले तांश्च जघ्नतुः। बलञ्च कंसप्रहितं हत्वा शालामुखात्ततः निष्क्रम्य चेरतुर्हृष्टौ निरीक्ष्य पुरसम्पदः। तयोस्तदद्भुतं वीर्यं निशाम्य पुरवासिनः तेजः प्रागल्भ्यं रूपं च मेनिरे विबुधोत्तमौ। तयोर्विचरतोऽस्वैरमादित्योस्तमुपेजिवान् कृष्णरामौ वृतौ गोपैः पुराच्छकटमीयतुः।
गोप्यो मुकुन्दविगमे विरहातुराया आशासताशिषऋता मधुपुर्यभूवन् सम्पश्यतां पुरुषभूषणगात्रलक्ष्मीं हित्वेतरान्नु भजतश्च कमेजनं श्रीः अवनिक्ताङ्घ्रिजुगलौ भुक्त्वा क्षीरोपसेचनम् ऊषतुस्तां सुखं रात्रिं ज्ञात्वा कंसचिकीर्षितम् कंसस्तु धनुषो भङ्गं रक्षिणां स्वबलस्य च वधन्निशम्य गोविन्द रामविक्रीडितं परम् दीर्घप्रजागरो भीतो दुर्निमित्तानि दुर्मतिः बहून्यचष्टोभयथा मृत्योर्दौत्यकराणि च अदर्शनं स्वशिरसः प्रतिरूपे च सत्यपि असत्यपि द्वितीये च द्वैरूप्यं ज्योतिषां तथा छिद्रप्रतीतिश्छायायां प्राणघोषानुपश्रुतिः स्वर्णप्रतीतिर्वृक्षेषु स्वपदानामदर्शनम् स्वप्ने प्रेतपरिष्वङ्गः खरयानं विषादनम् यायान्नलदमाल्येकस्तैलाभ्यक्तो दिगम्बरः अन्यानि चेत्थं भूतानि स्वप्नजागरितानि च पश्यन्मरणसन्त्रस्तो निद्राल्लेभेन चिन्तया व्युष्टायान्निशिकौरव्यसूर्ये चाद्भ्यः समुत्थिते कारयामास वैकं सोमल्लक्रीडामहोत्सवम् आनर्चुः पुरुषारङ्गं तूर्यभैर्यश्च जघ्निरे मञ्चाश्चालङ्कृतास्रग्भिः पताकाचैलतोरणैः तेषु पौराजानपदा ब्रह्मक्षत्रपुरोगमाः यथोपजोषं विविशो राजानश्च कृतासनाः कंसः परिवृतो मात्यैराजमञ्च उपाविशत् मण्डलेश्वरमध्यस्थो हृदयेन विदूयता वाद्यमानेषु तूर्येषु मल्लतालोत्तरेषु च मल्लास्वलङ्कृता दृप्ताः सोपाध्यायाः समाविशन् चाणूरो मुष्टिकः कूटः शलस्तोशल एव च त आसेदुरुपस्थानं वल्गुवाद्यप्रहर्षिताः नन्दगोपादयो गोपा भोजराजसमाहुताः निवेदितोपायनास्ते एकस्मिन् मञ्च आविशन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे मल्लरङ्गोपवर्णनं नाम 24 सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।